नमस्कार। यह कार्यक्रम भास्वती प्रथम भाग एकादश वर्गाय संस्कृतस्य पाठ्यपुस्तकम् के दशम पाठ यद्भूत हितम् तत्स्यतम् से ली गई है। प्रस्तुत कथा विश्व प्रसिद्ध संस्कृत कथाकार आचार्य केशव चंद्र द्वारा लिखित कथा संग्रह से संकलित की गई है। भारत वर्ष में प्राचीन काल से ही दादा दादी और नाना नानी की कहानियां प्रचलित है। परंपरागत रूप में लिखी हुई ये कथाएं बाल पाठकों के मानसिक संस्कार को बनाए रखने में सक्षम है। प्रस्तुत कथा में उस सत्य की वास्तविक सत्यता प्रमाणित की गई है जो सदैव विश्व के लिए श्रेयस्कर हो। आइए देखते हैं इस कार्यक्रम का प्रथम भाग। इसे सरल भाषा में समझाने के लिए हमारे साथ है डॉक्टर बिपिन बिहारी सतपति जी। प्रिय छात्रा है, स्वागतम, सुस्वागतम। भवन्तः जानन्ति वा सत्यं ब्रूयात् प्रियं ब्रूयात् मा ब्रूयात् सत्यम प्रियम्। अर्थात सत्यं वदेत् प्रियं वदेत् परंतु मा वदेत् सत्यम प्रियम् यत् सत्यम अप्रियम् भवति तादृशं सत्यं कदापि न वक्तव्यम्। अयि छात्राः अधुना एकादश वर्गस्य संस्कृत पाठ्यम् अस्ति। पुस्तकस्य नाम स्मरन्ति वा? पुस्तकस्य नाम भास्वती। अधुना गद्यपाठः यद् भूतहितं तत् सत्यम् इति विषयः। तर्हि भूतहितम् इत्युक्ते किम्? भूतहितं नाम प्राणिहितं जनहितं समाजहितं यत् सत्यं तदपि सत्यं भवति। संस्कृतसाहित्ये विशिष्टकथाकारः कविवरः विद्वन्मणि प्रोफेसर केशवचन्द्र दासः यद्भूतहितं तत् सत्यम् इति विषयस्य रचयिता। एकदा नामकः लघुकथासङ्ग्रहः इति तस्य महान् आकर्षकग्रन्थः। तर्हि ग्रन्थस्य नाम स्मरन्ति वा? एकदा। तस्मात् लघुकथासङ्ग्रहात् यद्भूतहितं तत् सत्यम् इति विषयः समानितः। लोकशिक्षणीयकथा सर्वदा समाजस्य हितं साधयति। यद्भूतहितं तत् सत्यम् इति कथाच्छलेन आधुनिकयुगे स्वच्छताधारणया परिवेशसुरक्षानिमित्तं लेखकः प्रचोदयति। तर्हि अधुना कथां पठामः। एकः ग्रामः, ग्रामसमीपे एका पुष्करिणी, पुष्करिण्याः नाम पद्मिनी। तर्हि पुष्करिण्याः नाम किं? पद्मिनी। पुष्करिणी नाम सरोवरः। तस्मिन् सरोवरे ग्रामजनाः स्नानं कुर्वन्ति, स्नानेन आनन्दमपि अनुभवन्ति। न केवलं स्नानं कुर्वन्ति अपि तु तत्र वसनं क्षालयन्ति। अर्थात् स्वस्ववस्त्रक्षालनं कुर्वन्ति। पुनरपि तस्मात् सरोवरात् जलमानीय पिबन्ति। पुनः तेन जलेन पाकादिकर्म अर्थात् रन्धनकर्म कुर्वन्ति। एतत् आश्चर्यं यत् तस्मिन् सरोवरे गोमेषछागादीनां स्नानमपि कारयन्ति। अर्थात् गृहपालितपशूनां स्नानं तत्रैव सम्पादयन्ति। पुष्करिणीं परितः नाना वृक्षाः सन्ति। पुष्करिण्याः अपरपार्श्वे एकः आश्रमः शोभते। तस्मिन् आश्रमे
एकः मुनिः निवसति। कः निवसति? मुनिः निवसति। स मुनिः तस्यां पुष्करिण्यां तर्पणादिकं कर्म करोति। सः वारं वारं ग्रामजनान् अनुनयति, उपदिशति। किम् अनुनयति जानन्ति वा? पुष्करणी जलं न प्रदूषयन्तु। परन्तु कोऽपि जनः तस्य मुनेः उपदेशं न शृणोति। एकदा स मुनिः चिन्तामग्नः भवति, किं करणीयं, केन प्रकारेण, केन उपायेन ग्रामजनाः बोधयितव्याः। पुष्करिणी पङ्कपरिपूर्णा, पुष्करिणीतः पङ्कोद्धारः न भवति, प्रतिदिनं जलं प्रदूषितं भवति। तत् प्रदूषितं जलं पीत्वा जनाः रोगग्रस्ताः भवन्ति। कथं जनाः बोधनीयाः, वारणीयाः इति मुनिः चिन्तयति। अस्मिन् समये दूरात् कोलाहलः श्रुतः। मुनिः आश्रमात् बहिः आगत्य अपश्यत् यत् केचन जनाः एकं बालकं ताडयन्ति, इति ते प्रहारयन्ति, पुनरपि तं भर्त्सयन्ति, गालिं कुर्वन्ति। स बालकः भयेन कम्पमानः क्रन्दति। मुनिः तत्र गत्वा जनान् वारयित्वा अपृच्छत्, भो जनाः, किमर्थं भवन्तः एनं बालकं ताडयन्ति, किमत्र कारणं? ते जनाः कथितवन्तः, हे महात्मन्, एष बालकः मिथ्यावादी, सर्वदा मिथ्याभाषणं करोति, विना कारणं सर्वान् प्रतारयति, अधुना एव अस्मान् प्रतारितवान्। एतत् श्रुत्वा मुनिः तं बालकम् अपृच्छत्, अरे वत्स, सर्वदा मिथ्या वदसि, सत्यं न वदसि? बालकः कम्पितकण्ठेन कथितवान्, महात्मन्, सत्यं किम्? मुनिः सधीरम् उक्तवान्, त्वं न जानासि, भयं मा कुरु, मया साकम् आगच्छ। एवं कथयित्वा स मुनिः बालकं करे धृत्वा आश्रमं प्रति तम् आनीतवान्। मुनिः चिन्तयति, अयमेव समुचितः समयः, अस्मिन् अवसरे ग्राम्यजनाः निश्चयेन शिक्षयितव्या। एवं विचिन्त्य मुनिः बालकम् अपृच्छत्, अरे बालक, तव नाम किम्? स बालकः कथितवान्, मम नाम कृष्णः। पुनः मुनि पृच्छति, त्वं केन प्रकारेण मिथ्या कथयसि? बालकः वदति, यथेच्छं कथयामि, इच्छते मम इच्छा तथा भवति, तथा मिथ्या कथयामि। मुनिः वदति, तर्हि इमां पुष्करिणीं विलोक्य किमपि मिथ्या कथय। एतत् श्रुत्वा बालकः कृष्णः प्रसन्नः, प्रीतः सञ्जातः, सहर्षम् अवर्णयत्, अस्मिन् जले एको महान् मत्स्यः निवसति, भोजनाः, आगच्छत, पश्यत कीदृशं स महामत्स्यः जले खेलति। एतत् श्रुत्वा मुनिः अवदत्, अरे वत्स, साधु साधु, सम्यक् चिन्तितं, धन्यवादः। तर्हि श्वः नाम आगामिदिवसे प्रातः ग्रामजनान् एतावत् कथय। परन्तु
स बालकः कृष्णः किञ्चित् कुण्ठितः भवति। स कथयति नहि नहि ग्राम्यजनाः माम् ताडयिष्यन्ति। मुनिः बोधयति अरे कृष्ण त्वं माम् एव साक्षीकरिष्यसि। एतत् श्रुत्वा कृष्णः प्रसन्नः जातः। अपरस्मिन् प्रभाते कृष्णः ग्रामस्य प्रतिमार्गं गत्वा जनान् अवदत्, भो जनाः अस्यां पुष्करिण्याम् एकः महान् मत्स्यः अस्ति, अहं दृष्टवान् अस्मि। कृष्णस्य एतद् वचनं श्रुत्वा केचन ग्राम्यजनाः अकथयन्, अरे कृष्ण त्वं मिथ्यावादी, तव वचने को विश्वास, त्वं प्रवञ्चक। एतत् श्रुत्वा तत्क्षणं कृष्णः अवदत्, यदा अहं पुष्करिण्यां महामत्स्यम् अपश्यं तदा मया सह मुनिः अपि आसीत्, सोऽपि अपश्यत्, आगच्छत तं मुनिं पृच्छत। एतत् श्रुत्वा कृष्णस्य वचसि ग्राम्यजनाः विश्वासं कृतवन्तः। अपरदिने सर्वे मिलित्वा पुष्करिणीं प्रविष्टाः, बहुमत्स्यान् गृहीतवन्तः, परन्तु महामत्स्यस्य सन्धानं न प्राप्तवन्तः। दिनपूर्णं ते तत्र अन्वेषणं कृतवन्तः। सायंकाले नितरां विरक्ताः सञ्जाताः। ते जनाः मुनेः समीपम् आगत्य सरोषम् अवदन्, हे मुनिवर, भवान् अपि अस्मान् प्रतारयति। मुनेः सधीरं कथयति, अरे महामत्स्यः किं सरलतया धर्तुं शक्यते, धैर्यधारणं कुरुत, तदर्थं श्रमः आवश्यक। श्रूयतां श्वः प्रभाते पुष्करिण्याः बन्धच्छेदं कृत्वा जलं निष्कासयत। सर्वे ग्रामजनाः मुनेः वचनं श्रुत्वा प्रसन्नाः सञ्जाता। तत्दिने रात्रौ तेषां ग्राम्यजनानां नेत्रयोः निद्रा नागता। प्रातः ते पुष्करणी समीपम् आगत्य प्रथमतः तटवर्ती वृक्षाणां छेदनं कृतवन्तः। आज आपने देखा संस्कृत कार्यक्रम यद्भूत हितम तत्स्यतम का प्रथम भाग। अगले अध्याय में आप देखेंगे यही संस्कृत कार्यक्रम यद्भूत हितम तत्स्यतम का द्वितीय भाग। नमस्कार।